च वै नमः नमो निर्मांसदेहाय दीर्घस्मसृजटाय च नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः नमो दीर्घाय शुष्काय कालदंष्ट्र नमोस्तु ते नमोस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने नमस्ते सर्वभक्षाय बलिमुख नमोस्तु ते सूर्यपुत्र नमस्तेस्तु भास्कराभयदाय च अधो दृष्टे नमस्तेस्तु संवर्तक नमोस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कस्य पात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्यादरोरगाः त्वया विलोकिताः सर्वे नासं यान्ति समूलतः नमस्ते कोणसंस्थाय पिङ्गलाय नमोस्तु ते नमस्ते भव्ररूपाय कृष्णाय च नमोस्तु ते नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दरूपाय शनैश्चर नमोस्तु ते प्रसादं कुरु मे देवा मरार्थोऽहमुपागतः प्रसादं कुरु देवी सा दीनस्य प्रणतस्य च साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनाथाय अष्टमम् अनाथनाथवे नवमं निराडम्बराय दशमं दत्तावतारिणे एतानि दशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः ॐ शान्ति शान्ति शान्तिः इति श्री साईनाथ कष्टनिवारणस्तोत्रं सम्पूर्णम्।
प्रथमं साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनाथाय अष्टमं अनाथनाथवे नवमं निराडम्बराय दशमं दत्तावतारिणे एतानि दशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः ॐ शान्ति शान्ति शान्तिः इति श्री साईनाथ कष्टनिवारणस्तोत्रं सम्पूर्णम्।
ॐ नमः कृष्णाय नीलाय स्थितिकण्ठ निभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घस्मसृजटाय च नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्कराभयदाय च अधो दृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते तपसा दत्तदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु तस्य पात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्यादरोरगाः त्वया विलोकिताः सर्वे नासं यान्ति समूलतः नमस्ते कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते भव्ररूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दरूपाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु मे देवा मरार्थोऽहमुपागतः प्रसादं कुरु देवी सा दीनस्य प्रणतस्य च साईनाथाय द्वितीयं द्वारकामायिने तृतीयं तीर्थराजाय चतुर्थं भक्तवत्सले पञ्चमं परमात्माय षष्ठमं च शिरडीवासिने सप्तमं सद्गुरुनाथाय अष्टमं अनाथनाथवे नवमं निराडम्बराय दशमं दत्तावतारिणे एतानि दशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वकष्टभयान्मुक्तः
भवतु साईनाथ गुरु कृपः। ॐ शांति शांति शांतिः। इति श्री साईनाथ कष्ट निवारण स्तोत्रम् संपूर्णम्। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले, पंचमं परमात्माय, षष्ठमं च शिरडीवासिने, सप्तमं सद्गुरुनाथाय, अष्टमं अनाथनाथवे, नवमं निराडंबराय, दशमं दत्तावतारिणे। येतानि दशनामानि त्रिसंध्यं यः पठेन्नरः, सर्वकष्ट भयान्मुक्तो साईनाथ गुरु कृपः। ॐ शांति शांति शांति। इति श्री साईनाथ कष्ट निवारण स्तोत्रम् संपूर्णम्।
ऋणनाशं करोतु मे। षष्ठमं च शिरडीवासिनी
సప్తమం సద్గురునాథాయ అష్టమం అనాథనాథవే నవమం నిరాడంబరాయ దశమం దత్తావతారిణే ఏతాని దశనామాని త్రిసంధ్యం యః పఠేన్నరః సర్వకష్టభయాన్ముక్తో సాయినాథ గురుకృపః ఓం శాంతి శాంతి శాంతిః ఇతి శ్రీ సాయినాథ కష్ట నివారణ స్తోత్రం సంపూర్ణం. ప్రథమం సాయినాథాయ, ద్వితీయం ద్వారకామాయినే, తృతీయం తీర్థరాజాయ, చతుర్థం భక్తవత్సలే, పంచమం పరమాత్మాయ, షష్ఠమం చ శిరిడీవాసినే, సప్తమం సద్గురునాథాయ, అష్టమం అనాథనాథవే, నవమం నిరాడంబరాయ, దశమం దత్తావతారిణే, ఏతాని దశనామాని త్రిసంధ్యం యః పఠేన్నరః సర్వకష్టభయాన్ముక్తో సాయినాథ గురుకృపః. ఓం శాంతి శాంతి శాంతిః. ఇతి శ్రీ సాయినాథ కష్ట నివారణ స్తోత్రం సంపూర్ణం. విశ్వామిత్రేణ పూజితః
सदैव।